श्रीमते रामचयनमः यश्चक्रे देवराजस्य मङ्गलाशासनम् मुदात्तं वन्दे रम्य च मातृमुनिं विसुवाक्वरं मङ्गलं वेदसो वेदि मेदिने गृहमेदिने वरधाय दयादाम्ने धीरोदाराय मङ्गलं वाचिमे देवपाहोमे धातुरुत्तरवेदितः उदिताय हुतादग्ने उदाराङ्गाय मङ्गलम् यजमानं विधिं वीक्ष्य स्मयमानमुखश्चये दयमानदृशे तस्मै देवराजाय मङ्गलं वारिधस्याम वपुषे विराजत्पीठवाससे वाराणाचलवासाय वारिजाक्षाय मङ्गलम् अद्यापि सर्वभूतानामभीष्टफलदायिने प्रणदार्तिहरायास्तु प्रभवे मम मङ्गलम् दिव्यावयवसौन्दर्य दिव्यावरणहेतये दन्तावलगिरिसाय देवराजाय मङ्गलं पुरुषाय पुराणाय पुण्यकोटिनिवासिने पुष्पितोदारकल्पतृकमनीयाय का मङ्गलं काञ्चनाचलशृङ्गाग्र कालमेघानुसारिणे सुपर्णांसावतंसाय सुरराजाय मङ्गलं भोगापवर्गयोरेकं वाञ्चिदभ्योत त्वयं श्रीमत्त्वरदराजाय महोदार य मङ्गलम् मदङ्गजात्रितुङ्गाग्र शृङ्गशृङ्गारवर्ष्मने श्रिंग महाकृपाय मद्रक्षा दीक्षितायास्तु मङ्गलम् श्रीकाञ्चीपूर्णमिश्रेण प्रीत्या सर्वापि वासिने अतितार्चव्यवस्थाय हस्तद्रीशाय मङ्गलम् अस्तु श्रीस्तनकस्तूरिवासनाद्वासितोरसे देवराजाय मङ्गलम् मङ्गलाशासनपरैः मदाचार्यपुरोगमे सर्वैश्च पूर्वे राजादे सकृतायास्तु मङ्गलं जियर्तिर्वडिगळे शरणं।